नमस्ते प्रिय प्रेक्षकाः। अत्र वयं श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः षष्ठतमः श्लोकः अत्र चर्चां कुर्मः। आदौ अहं श्लोकं पठामि। न जैदद्विद्मः करयन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिता प्रमुखे धर्तराष्ट्राः। अथ श्लोकस्य पदच्छेदः। न च एतद् विद्मः कदरन्यः गरीयः यद्वा जयेम यदि वा न जयेयुः यान् एव हत्वा न जिजीविषामः ते अवस्थिताः प्रमुखे धार्तराष्ट्राः। अथ श्लोकस्य अन्वयः। यद्वा जयेम यदि वा न जयेयुः कदरन्यः गरीयः एतद् च न विद्मः यान् हत्वा न जिजीविषामः एव ते धार्तराष्ट्राः प्रमुखे अवस्थिताः। अथ श्लोकस्य सारांशश्च वयं चर्चां कुर्मः। युद्धे वयं जिताः भवेम उत पराजिताः वा अनयोः किम् उत्तमं वा समीचीनमिति वयं न जानामि। यान् वधित्वा वयं जीवन् अनिच्छन्तः वर्तन्ते ते दुर्योधनादयः मम पुरतः एव वर्तन्ते। धन्यवादः।